अस पञ्चाशः सर्गः तमुद्वीक्ष्य महाबाहुः पिङ्गाक्षं प्रतस्थितं रोषेण महताविष्टो रावणो लोकरावणः तमुद्वीक्ष्य महाबाहुः पिङ्गाक्षं प्रतस्थितं रोषेण महताविष्टो रावणो लोकरावणः शङ्काहतात्मा दद्यौ स कपीन्द्रं तेजसावृतं किमेष भगवान्नन्दी भवेत् साक्षादिहागतः येन शप्तोऽस्मि कैलासे मया सञ्चालिते पुरा सोऽयं वानरमूर्ति स्यात् किं स्विद्बाणोऽपि वासुरः स राजा रोषतां राक्षः प्रहस्तं मन्त्रिसत्तमं कालयुक्तमुवाचेदं वचो विपुलमर्थवत् दुरात्मा पृच्छतामेषः कुतः किं वास्य कारणं वनभङ्गे च कोऽस्यार्थो राक्षसीनां च तर्जने मत्पुरीमप्रदृश्यां वा गमने किं प्रयोजनम् आयोधने वा किं कार्यं पृच्छतामेष दुर्मतिः रावणस्य वचः श्रुत्वा प्रहस्तो वाक्यमब्रवीत् समाश्वसिः भद्रं ते नभिः कार्या त्वया कपे यदि तावत्त्वमिन्द्रेण प्रेषितो रावणालयं तत्त्वमाख्याहि मा भूत्ते भयं वानरमोक्ष्यसे यदि वै श्रवणस्य त्वं यमस्य वरुणस्य वा चाररूपमिदं कृत्वा प्रविष्टो नः पुरीमिमां विष्णुना प्रेषितो वापि दूतो विजयकाङ्क्षिणा न हि ते वानरं तेजो रूपमात्रं तु वानरं तत्त्वतः कथयस्वाद्य तत्त्वतः कथयस्वाद्य ततो वानरमोक्ष्यसे अनृतं वदतश्चापि दुर्लभं तव जीवितम् अथवा यन्निमित्तं ते प्रवेशो रावणालये एवमुक्तो हरिवरः तदा रक्षो गणेश्वरम् अब्रवीन्नास्ति शक्रस्य यमस्य वरुणस्य वा धनदे ननमे सख्यं विष्णुना नास्मि चोदितः जातिरेव मम त्वेषा वानरोऽहमिहागतः दर्शने राक्षसेन्द्रस्य दुर्लभे तदिदं मया वनं राक्षसराजस्य दर्शनार्थे विनाशितं ततस्ते राक्षसाः प्राप्ताः बलिनो युद्धकाङ्क्षिणः रक्षणार्थं तु देहस्य प्रतियुद्धा मया रणे अस्त्रपाशैर्न शक्योऽहं बन्धुं देवासुरैरपि पितामहादेववरो ममाप्येषोऽभ्युपागतः राजानं द्रष्टुकामेन मयास्त्रमनुवर्तितं विमुक्तो ह्यहमस्त्रेण राक्षसैस्त्वभिपीडितः केनचिद्राजकार्येण सम्प्राप्तोऽस्मि तवान्तिकं दूतोऽहमिति विज्ञेयो राघवस्यामि तौजसः श्रूयतां चापि वचनं मम पथ्यमिदं प्रभो दूतोऽहमिति विज्ञेयो राघवस्यामि तौजसः श्रूयतां चापि वचनं मम पथ्यमिदं प्रभो इति श्रीमद्रामायणे सुन्दरकाण्डे पञ्चाशत् सर्गः।